నా పేరు హాస్యప్రియ. మా నాన్న పేరు కళ్యాణరామ్. మా అమ్మ పేరు కృష్ణవల్లి. నేను థర్డ్ క్లాస్ చదువుతున్నాను. నేను 10th చాప్టర్ చెప్పబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అథ దశమోऽధ్యాయः విభూతియోగः. శ్రీభగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా న మే విదుఃసురగణాః ప్రభవం న మహర్షయः అహమాదిర్హి దేవానాం మహర్షీణాం చ సర్వశః యో మామజమనాదిం చ వేత్తి లోకమహేశ్వరం असम्मूढः समत्तेषु सर्वपापैः प्रमुच्यते बुद्धिज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः महर्षयः सत्त्वपूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोक इमा प्रजाः एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परम् अपरं तश्च मान्नित्यं तुष्यन्ति च रमन्ति च నాన్న तेषां మళ్ళీ మళ్ళీ सततं చెప్పు. బోధయంతః పరస్పరం. నెక్స్ట్ కథయంతశ్చ. कथयन्तश्च मान्नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजन्तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता अर्जुन उवाच अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भव पुरुषं शाश्वतं दिव्यम् आदिदेववजं विभुम् आहुस्त्वामृषयः सर्वे देवर्षिर्नारदस्तदा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्रुतं मन्ये यन्त्वां वदसि केशव न हि ते भगवं व्यक्तिं विधुर्देवानदानवाः स्वयमेव आत्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः प्रादि प्रादिर्विभूतिभिर्लोकान् याभिर्विभूतिभिर् याभिर्विभूतिभिर्लोकान् इमां स्वं व्याप्य तिष्ठति कथं यज्ञानयं योगिन् त्वां तदा మళ్ళీ परिचिन्तयन् మళ్ళీ కథం విద్యామహం యోగిన్. కథం విద్యామహం యోగిన్. कथं विद्यामहं योगिन् त्वां तदा परिचिन्तयन् केषु केषु च भावेषु सिद्ध्योऽसि परमं मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतं श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरुश्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुणाकेश सर्वभूताशयस्थितः अहमादिश्य मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषारविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि
चेतन रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोधसां च मुख्यं मां विद्धिपाद बृहस्पतिं सेनानीनामहं स्कन्दः విద్ధి పార్థ सरस् కరెక్ట్ అండి చెప్పండి. विद्धिपाद బృహస్పతి विद्धिपाद కరెక్ట్ అని చెప్పు. विद्धिपाद बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं विरामस्मि महर्षीणां भृगुरहं महर्षीणां भृगुरहं विरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षिन्ना ततस्तदा असितो देवलो व्यासः దేవర్షి నాంచ నారద నాన్న. మళ్ళీ ఒకసారి చెప్పు. అశ్వత్థ अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैस्तवस्वानां विद्धिपात् विद्धिमामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि नमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कामः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयक्षपक्षिणां पवनः पवतामस्मि रामशस्त्रभृतामहं जशानामकरश्चास्मि श्रोतसामस्मि जाह्नवी सर्गानामादिरन्तश्च मध्यं चैवाहमर्जुन सर्गानामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वत्सामासिकस्य च अहमेवाक्षयकालः दाताहं विश्वतोमुखः मृत्युः सर्वहरश्चापम् उद्भवश्च भविष्यता कीर्तिश्रीर्वाच नारीणां स्मृतिर्वेदा कृतिः क्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं कुतुवाकुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मिर्व्यवसायोऽस्मि तत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषता मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्छापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्यात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष तूद्देशतः प्रोक्तः विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीवदूर्जितमेव वा तत्तदेवावतच्छत्वं मम तेजोंश सम्भवम् अथवा बहुनैतेन ज्ञातेन तवार्जुन विष्टभ्याहमिमं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। నానా ఇక్కడ చూడు నాన్న. ఫస్ట్ శ్లోకాలు ఆ భూయ ఏవ మహాబాహో, అక్కడ మహాప్రాణం లేదు నాన్న, బాహో అనకూడదు, బాహో అనాలి. ఓకేనా? అట్లాగే ఈ ఈ చాప్టర్ బాగానే చెప్పానన్నా. కొన్ని చోట్లేమో మహాప్రాణాలు వదిలేస్తున్నావు, కొన్ని చోట్లేమో లేని చోట పెడుతున్నావు. ఇక్కడ ఒకసారి చూడు నాన్న, 15 శ్లోకాలు భూత భావన భూతేశ, భూతేశకి వదిలేస్తావు మళ్ళీ. ఓకేనా? అలాగే ఇంకొక శ్లోక ఇక్కడ
పర్వాలేదు, ఇంత ముందు కంటే కూడా బాగానే చెప్పు ఈ చాప్టర్ మాత్రం. ఇక్కడ ధనంజయ. 37 లో నాన్న అక్కడ విసర్గ ధనంజయ. ఓకేనా. ఓకే అమ్మ. జయ గురుదత్త నాన్న. జై